यथा प्रत्यूष समये चतुर्णाम सागरांभसाम पूर्णैर्घटैः प्रतीक्षद्वम् तथा कुरुत वानराः एव मुक्ता महात्मानः वानरा वारणोपमाः उत्पेतुर्गगनम् शीघ्रम् गरुडानिलशीघ्रगाः जाम्बवांश्च सुषेणश्च वेगदर्शी च वानरः ऋषभश्चैव कलशान् जलपूर्णानथानयन् नदीशतानाम् पञ्चानाम् जलम् कुम्भेषु चाहरन् पूर्वात् समुद्रात् कलशम् जलपूर्णमथानयत् सुषेणः सत्त्वसम्पन्नः सर्वरत्नविभूषितम् ऋषभादक्षिणात्तूर्णम् समुद्रात् जलमाहरत् रक्तचन्दनशाखाभिः संवृतम् काञ्चनम् घटम् गवयः पश्चिमात्तोऽयम् आजहारमहार्णवात् रत्नकुम्भेन महता शीतम् मारुतविक्रमः उत्तराच्च जलम् शीघ्रम् गरुडानिलविक्रमः आजहारसधर्मात्मा नलः सर्वगुणान्वितः ततस्तैः वानरश्रेष्ठैः आनीतम् प्रेक्ष्य तज्जलम् अभिषेकाय रामस्य शत्रुघ्नः सचिवैः सह पुरोहिताय श्रेष्ठाय सुहृद्भ्यश्च न्यवेदयत् ततः स प्रयतो वृद्धः वसिष्ठो ब्राह्मणैः सह रामम् रत्नमये पीठे सह सीतम् न्यवेशयत् वसिष्ठो वामदेवश्च जाबालिरत काश्यपः कात्यायनः सुयज्ञश्च गौतमो विजयस्तथा अभ्यषिञ्चन् नरव्याघ्रम् प्रसन्नेन सुगन्धिना सलिलेन सहस्राक्षम् वसवो वासवम् यथा ततः स प्रयतो वृद्धः वसिष्ठो ब्राह्मणैः सह रामम् रत्नमये पीठे सह सीतम् न्यवेशयत् वसिष्ठो वामदेवश्च जाबालिरत काश्यपः कात्यायनः सुयज्ञश्च गौतमो विजयस्तथा अभ्यषिञ्चन् नरव्याघ्रम् प्रसन्नेन सुगन्धिना सलिलेन सहस्राक्षम् वसवो वासवम् यथा